अथ श्री शिवकृता श्रीगणेशस्तुतिः। श्रीशिव उवाच त्वमेव विश्वेश्वर विश्वरूप विश्वं सृजत्स्यसि पासि देव शुभाशुभं कर्म निरीक्ष्य तस्य ददासि भोगं विविधं गणेश ब्रह्मेङ्गितात्ते जगतिं विधत्ते तद्रक्षणं चैव हरिस्थताहं संहारकारिह चराचरस्य विभागकृत्यं हि गुणत्रयस्य तव प्रसादाद्धरिरब्जजोऽपि शिवश्च शक्तो निजकर्मसिद्ध्ये त्वया विना वेदविवितिर्वृथा स्यात् त्वदीयशक्त्या सुरशत्रुनाशः अनन्तशक्तिः प्रकृतिः पुरा त्वं समर्च्य दुष्टं महिषं जगान यच्छ्वासनिर्धूतनगप्रतात भीतं जगत्कृष्णमिदं ररक्ष त्वमप्रमेयोऽखिललोकसाक्षी त्वमव्ययः कारणकारणं च वेदाविकुण्ठास्त्वयि सर्व एव शेषोधराभृत्तव भक्तितो हि त्वामेव नत्वा परिपूजयन्तः सन्तो यजन्ते मनसा स्मरन्तः त्वय्येव भक्तिं परिकल्पयन्तो मुक्तिं भजन्ते परिवृत्तिहीनः अनेकरूपङ्घ्रिविलोचनस्त्वम् अनेकशीर्षश्रुतिबाहुजिह्वः अनन्तविज्ञानघनो ह्यनेक ब्रह्माण्डहेतुः परमप्रकाशः तव प्रसादादविमुक्तमेतद्दृष्टं चिराद्यत्नवताखिलेश। मुनिरुवाच एवं स्तुत्वा च सम्पूज्य प्रार्थयामास शङ्करः गतं विरहदुःखं मे प्राप्य वाराणसीं पुरीम् इदानीं सर्वदा रक्ष मद्भक्तांश्च पुरीमिमां विना प्रसादं ते न स्यात् काशीवासः कदाचन दण्डप्राणिर्भैरवस्य तेऽपि तस्य कृपा भवेत् तारकं ब्रह्म तस्यान्ते दिशामि च न चान्यथा माघमासी चतुर्थ्यां यो भौमवारे विदूदये अपूपैर्मोदकैरन्यैरूपचारैः प्रपूजयेत् संहृत्य तस्य संकष्टं स्तोत्रपाठेन यो नुयात् तस्यापि सकलान् कामान् यच्च लक्ष्मीमनेकधा य इदं प्रातरुत्थाय त्रिसन्ध्यं वापि भक्तितः पठेत् स्तोत्रं सकृद्वापि भुक्तिर्मुक्तिश्च तस्य च अन्वेषयित्वा सर्वार्थान् विदधासि नृणामिह अतो ढुण्ढिरिति ख्यातस्त्रिलोक्यं त्वं भविष्यसि ढुण्ढिरित्येव तं नाम मुक्तिदं पापनाशनं स्मरणात् सर्वकार्याणां सिद्धिदं च भविष्यति इति शिवकृता श्रीगणेशस्तुतिः। ॐ तत्सत् श्रीगणेशार्पणमस्तु। अथ श्री शिवकृता श्रीगणेशस्तुतिः। श्रीशिव उवाच त्वमेव विश्वेश्वर विश्वरूप विश्वं सृजत्स्यसि पासि देव शुभाशुभं कर्म निरीक्ष्य तस्य ददासि भोगं विविधं गणेश ब्रह्मेङ्गितात्ते जगतिं विधत्ते तद्रक्षणं चैव हरिस्थताहं संहारकारिह चराचरस्य विभागकृत्यं हि गुणत्रयस्य तव प्रसादाद्धरिरब्जजोऽपि शिवश्च शक्तो निजकर्मसिद्ध्ये त्वया विना वेदविवितिर्वृथा स्यात् त्वदीयशक्त्या सुरशत्रुनाशः अनन्तशक्तिः प्रकृतिः पुरा त्वं समर्च्य दुष्टं महिषं जगान यच्छ्वासनिर्धूतनगप्रतात भीतं जगत्कृष्णमिदं ररक्ष त्वमप्रमेयोऽखिललोकसाक्षी त्वमव्ययः कारणकारणं च वेदाविकुण्ठास्त्वयि सर्व एव शेषोधराभृत्तव भक्तितो हि त्वामेव नत्वा परिपूजयन्तः सन्तो यजन्ते मनसा स्मरन्तः त्वय्येव भक्तिं परिकल्पयन्तो मुक्तिं भजन्ते परिवृत्तिहीनः अनेकरूपङ्घ्रिविलोचनस्त्वम् अनेकशीर्षश्रुतिबाहुजिह्वः अनन्तविज्ञानघनो ह्यनेक ब्रह्माण्डहेतुः परमप्रकाशः तव प्रसादादविमुक्तमेतद्दृष्टं चिराद्यत्नवताखिलेश। मुनिरुवाच एवं स्तुत्वा च सम्पूज्य
प्रार्थयामास शङ्करः। गतं विरहदुःखं मे प्राप्य वाराणसीं पुरीम् इदानीं सर्वदा रक्ष मद्भक्तांश्च पुरीमिमाम्। विना प्रसादं ते न स्यात् काशीवासः कदाचन दण्डप्राणिर्भैरवस्य तेऽपि तस्य कृपा भवेत्। तारकं ब्रह्म तस्यान्ते दिशामि च न चान्यथा माघमासी चतुर्थ्यां यो भौमवारे विदुदये। अपूपैर्मोदकैरन्यैरूपचारैः प्रपूजयेत् संहृत्य तस्य सङ्कष्टं स्तोत्रपाठेन यो नुयात्। तस्यापि सकलान् कामान् यच्छ लक्ष्मीमनेकधा य इदं प्रातरुत्थाय त्रिसन्ध्यं वापि भक्तितः पठेत् स्तोत्रं सकृद्वापि भुक्तिर्मुक्तिश्च तस्य च अन्वेषयित्वा सर्वार्थान् विदधासि नृणामिह। अतो ढुण्ढिरिति ख्यातस्त्रिलोक्यं त्वं भविष्यसि। ढुण्ढिरित्येव तं नाम मुक्तिदं पापनाशनं स्मरणात् सर्वकार्याणां सिद्धिदं च भविष्यति। इति शिवकृता श्रीगणेशस्तुतिः। ॐ तत्सत् श्रीगणेशार्पणमस्तु। अथ श्री शिवकृता श्रीगणेशस्तुतिः। श्रीशिव उवाच त्वमेव विश्वेश्वर विश्वरूप विश्वं सृजत्स्यसि पासि देव। शुभाशुभं कर्म निरीक्ष्य तस्य ददासि भोगं विविधं गणेश। ब्रह्मेङ्गितात्ते जगतिं विधत्ते तद्रक्षणं चैव हरिस्तथाहं। संहारकारिह चराचरस्य विभागकृत्यं हि गुणत्रयस्य। तव प्रसादाद्धरिरब्जजोऽपि शिवश्च शक्तो निजकर्मसिद्ध्ये। त्वया विना वेदविवितिर्वृथा स्यात् त्वदीयशक्त्या सुरशत्रुनाशः। अनन्तशक्तिः प्रकृतिः पुरा त्वं समर्च्य दुष्टं महिषं जगान। यच्छ्वासनिर्धूतनगप्रतात भीतं जगत्कृष्णमिदं ररक्ष। त्वमप्रमेयोऽखिललोकसाक्षी त्वमव्ययः कारणकारणं च। वेदाविकुण्ठास्त्वयि सर्व एव शेषोधराभृत्तव भक्तितो हि। त्वामेव नत्वा परिपूजयन्तः सन्तो यजन्ते मनसा स्मरन्तः। त्वय्येव भक्तिं परिकल्पयन्तो मुक्तिं भजन्ते परिवृत्तिहीनः। अनेकरूपङ्घ्रिविलोचनस्त्वम् अनेकशीर्षश्रुतिबाहुजिह्वः। अनन्तविज्ञानघनो ह्यनेक ब्रह्माण्डहेतुः परमप्रकाशः। तव प्रसादादविमुक्तमेतद्दृष्टं चिराद्यत्नवताखिलेश। मुनिरुवाच एवं स्तुत्वा च सम्पूज्य प्रार्थयामास शङ्करः। गतं विरहदुःखं मे प्राप्य वाराणसीं पुरीम् इदानीं सर्वदा रक्ष मद्भक्तांश्च पुरीमिमाम्। विना प्रसादं ते न स्यात् काशीवासः कदाचन दण्डप्राणिर्भैरवस्य तेऽपि तस्य कृपा भवेत्। तारकं ब्रह्म तस्यान्ते दिशामि च न चान्यथा माघमासी चतुर्थ्यां यो भौमवारे विदुदये। अपूपैर्मोदकैरन्यैरूपचारैः प्रपूजयेत् संहृत्य तस्य सङ्कष्टं स्तोत्रपाठेन यो नुयात्। तस्यापि सकलान् कामान् यच्छ लक्ष्मीमनेकधा य इदं प्रातरुत्थाय त्रिसन्ध्यं वापि भक्तितः पठेत् स्तोत्रं सकृद्वापि भुक्तिर्मुक्तिश्च तस्य च अन्वेषयित्वा सर्वार्थान् विदधासि नृणामिह। अतो ढुण्ढिरिति ख्यातस्त्रिलोक्यं त्वं भविष्यसि। ढुण्ढिरित्येव तं नाम मुक्तिदं पापनाशनं स्मरणात् सर्वकार्याणां सिद्धिदं च भविष्यति। इति शिवकृता श्रीगणेशस्तुतिः। ॐ तत्सत् श्रीगणेशार्पणमस्तु। अथ श्री शिवकृता श्रीगणेशस्तुतिः। श्रीशिव उवाच त्वमेव विश्वेश्वर विश्वरूप विश्वं सृजत्स्यसि पासि देव। शुभाशुभं कर्म निरीक्ष्य तस्य ददासि भोगं विविधं गणेश।
ब्रह्मेङ्गितात्ते जगतिं विदत्ते तद्रक्षणं चैव हरिस्थताहं संहारकारिह चराचरस्य विभागकृत्यं हि गुणत्रयस्य तव प्रसादाद्धरिरब्जजोऽपि शिवश्च शक्तो निजकर्मसिद्ध्ये त्वया विना वेदविवितिर्वृथा स्यात् त्वदीयशक्त्या सुरशत्रुनाशः अनन्तशक्तिः प्रकृतिः पुरा त्वं समर्च्य दुष्टं महिषं जगान यच्छ्वासनिर्धूतनगप्रतात भीतं जगत्कृष्णमिदं ररक्ष त्वमप्रमेयोऽखिललोकसाक्षी त्वमव्ययः कारणकारणं च वेदाविकुण्ठास्त्वयि सर्व एव शेषोधराभृत्तव भक्तितो हि त्वामेव नत्वा परिपूजयन्तः सन्तो यजन्ते मनसा स्मरन्तः त्वय्येव भक्तिं परिकल्पयन्तो मुक्तिं भजन्ते परिवृत्तिहीनः अनेकरूपङ्घ्रिविलोचनस्त्वम् अनेकशीर्षश्रुतिबाहुजिह्वः अनन्तविज्ञानघनो ह्यनेक ब्रह्माण्डहेतुः परमप्रकाशः तव प्रसादादविमुक्तमेतद्दृष्टं चिराद्यत्नवताखिलेश मुनिरुवाच एवं स्तुत्वा च सम्पूज्य प्रार्थयामास शङ्करः गतं विरहदुःखं मे प्राप्य वाराणसीं पुरीम् इदानीं सर्वदा रक्ष मद्भक्तांश्च पुरीमिमां विना प्रसादं ते न स्यात् काशीवासः कदाचन दण्डप्राणिर्भैरवस्य तेऽपि तस्य कृपा भवेत् तारकं ब्रह्म तस्यान्ते दिशामि च न चान्यथा माघमासी चतुर्थ्यां यो भौमवारे विदूदये अपूपैर्मोदकैरन्यैरूपचारैः प्रपूजयेत् संहृत्य तस्य संकष्टं स्तोत्रपाठेन यो नुयात् तस्यापि सकलान् कामान् यच्छ लक्ष्मीमनेकधा य इदं प्रातरुत्थाय त्रिसन्ध्यं वापि भक्तितः पठेत् स्तोत्रं सकृद्वापि भुक्तिर्मुक्तिश्च तस्य च अन्वेषयित्वा सर्वार्थान् विदधासि नृणामिह अतो ढुण्ढिरिति ख्यातस्त्रिलोक्यं त्वं भविष्यसि ढुण्ढिरित्येव तं नाम मुक्तिदं पापनाशनं स्मरणात् सर्वकार्याणां सिद्धिदं च भविष्यति इति शिवकृता श्रीगणेशस्तुतिः। ॐ तत्सत् श्रीगणेशार्पणमस्तु। अथ श्री शिवकृता श्रीगणेशस्तुतिः। श्रीशिव उवाच त्वमेव विश्वेश्वर विश्वरूप विश्वं सृजत्स्यसि पासि देव शुभाशुभं कर्म निरीक्ष्य तस्य ददासि भोगं विविधं गणेश ब्रह्मेङ्गितात्ते जगतिं विदत्ते तद्रक्षणं चैव हरिस्थताहं संहारकारिह चराचरस्य विभागकृत्यं हि गुणत्रयस्य तव प्रसादाद्धरिरब्जजोऽपि शिवश्च शक्तो निजकर्मसिद्ध्ये त्वया विना वेदविवितिर्वृथा स्यात् त्वदीयशक्त्या सुरशत्रुनाशः अनन्तशक्तिः प्रकृतिः पुरा त्वं समर्च्य दुष्टं महिषं जगान यच्छ्वासनिर्धूतनगप्रतात भीतं जगत्कृष्णमिदं ररक्ष त्वमप्रमेयोऽखिललोकसाक्षी त्वमव्ययः कारणकारणं च वेदाविकुण्ठास्त्वयि सर्व एव शेषोधराभृत्तव भक्तितो हि त्वामेव नत्वा परिपूजयन्तः सन्तो यजन्ते मनसा स्मरन्तः त्वय्येव भक्तिं परिकल्पयन्तो मुक्तिं भजन्ते परिवृत्तिहीनः अनेकरूपङ्घ्रिविलोचनस्त्वम् अनेकशीर्षश्रुतिबाहुजिह्वः अनन्तविज्ञानघनो ह्यनेक ब्रह्माण्डहेतुः परमप्रकाशः तव प्रसादादविमुक्तमेतद्दृष्टं चिराद्यत्नवताखिलेश मुनिरुवाच एवं स्तुत्वा च सम्पूज्य प्रार्थयामास शङ्करः गतं विरहदुःखं मे प्राप्य वाराणसीं पुरीम् इदानीं सर्वदा रक्ष मद्भक्तांश्च पुरीमिमां विना प्रसादं ते न स्यात् काशीवासः कदाचन दण्डप्राणिर्भैरवस्य तेऽपि तस्य कृपा भवेत्
तारकं ब्रह्म तस्यान्ते दिशामि च न चान्यथा माघमासी चतुर्थ्यां यो भौमवारे विदूदये अपूपैर्मोदकैरन्यैरूपचारैः प्रपूजयेत् संहृत्य तस्य संकष्टं स्तोत्रपाठेन यो नुयात् तस्यापि सकलान् कामान् यच्छ लक्ष्मीमनेकधा य इदं प्रातरुत्थाय त्रिसन्ध्यं वापि भक्तितः पठेत् स्तोत्रं सकृद्वापि भुक्तिर्मुक्तिश्च तस्य च अन्वेषयित्वा सर्वार्थान् विदधासि नृणामिह अतो ढुण्ढीरिति ख्यातस्त्रिलोक्यं त्वं भविष्यसि ढुण्ढिरित्येव तं नाम मुक्तिदं पापनाशनं स्मरणात् सर्वकार्याणां सिद्धिदं च भविष्यति इति शिवकृता श्रीगणेशस्तुतिः। ॐ तत्सत् श्रीगणेशार्पणमस्तु। अथ श्री शिवकृता श्रीगणेशस्तुतिः। श्रीशिव उवाच त्वमेव विश्वेश्वर विश्वरूप विश्वं सृजत्स्यसि पासि देव शुभाशुभं कर्म निरीक्ष्य तस्य ददासि भोगं विविधं गणेश ब्रह्मेङ्गितात्ते जगतिं विधत्ते तद्रक्षणं चैव हरिस्थताहं संहारकारिह चराचरस्य विभागकृत्यं हि गुणत्रयस्य तव प्रसादाद्धरिरब्जजोऽपि शिवश्च शक्तो निजकर्मसिद्ध्ये त्वया विना वेदविवितिर्वृथा स्यात् त्वदीयशक्त्या सुरशत्रुनाशः अनन्तशक्तिः प्रकृतिः पुरा त्वं समर्च्य दुष्टं महिषं जगान यच्छ्वासनिर्धूतनगप्रतात भीतं जगत्कृष्णमिदं ररक्ष त्वमप्रमेयोऽखिललोकसाक्षी त्वमव्ययः कारणकारणं च वेदाविकुण्ठास्त्वयि सर्व एव शेषोधराभृत्तव भक्तितो हि त्वामेव नत्वा परिपूजयन्तः सन्तो यजन्ते मनसा स्मरन्तः त्वय्येव भक्तिं परिकल्पयन्तो मुक्तिं भजन्ते परिवृत्तिहीनः अनेकरूपङ्घ्रिविलोचनस्त्वम् अनेकशीर्षश्रुतिबाहुजिह्वः अनन्तविज्ञानघनो ह्यनेक ब्रह्माण्डहेतुः परमप्रकाशः तव प्रसादादविमुक्तमेतद्दृष्टं चिराद्यत्नवताखिलेश मुनिरुवाच एवं स्तुत्वा च सम्पूज्य प्रार्थयामास शङ्करः गतं विरहदुःखं मे प्राप्य वाराणसीं पुरीम् इदानीं सर्वदा रक्ष मद्भक्तांश्च पुरीमिमां विना प्रसादं ते न स्यात् काशीवासः कदाचन दण्डप्राणिर्भैरवस्य तेऽपि तस्य कृपा भवेत् तारकं ब्रह्म तस्यान्ते दिशामि च न चान्यथा माघमासी चतुर्थ्यां यो भौमवारे विदूदये अपूपैर्मोदकैरन्यैरूपचारैः प्रपूजयेत् संहृत्य तस्य संकष्टं स्तोत्रपाठेन यो नुयात् तस्यापि सकलान् कामान् यच्छ लक्ष्मीमनेकधा य इदं प्रातरुत्थाय त्रिसन्ध्यं वापि भक्तितः पठेत् स्तोत्रं सकृद्वापि भुक्तिर्मुक्तिश्च तस्य च अन्वेषयित्वा सर्वार्थान् विदधासि नृणामिह अतो ढुण्ढीरिति ख्यातस्त्रिलोक्यं त्वं भविष्यसि ढुण्ढिरित्येव तं नाम मुक्तिदं पापनाशनं स्मरणात् सर्वकार्याणां सिद्धिदं च भविष्यति इति शिवकृता श्रीगणेशस्तुतिः। ॐ तत्सत् श्रीगणेशार्पणमस्तु। अथ श्री शिवकृता श्रीगणेशस्तुतिः। श्रीशिव उवाच त्वमेव विश्वेश्वर विश्वरूप विश्वं सृजत्स्यसि पासि देव शुभाशुभं कर्म निरीक्ष्य तस्य ददासि भोगं विविधं गणेश ब्रह्मेङ्गितात्ते जगतिं विधत्ते तद्रक्षणं चैव हरिस्थताहं संहारकारिह चराचरस्य विभागकृत्यं हि गुणत्रयस्य तव प्रसादाद्धरिरब्जजोऽपि शिवश्च शक्तो निजकर्मसिद्ध्ये त्वया विना वेदविवितिर्वृथा स्यात् त्वदीयशक्त्या सुरशत्रुनाशः
अनन्तशक्तिः प्रकृतिः पुरा त्वं समर्च्य दुष्टं महिषं जगान यच्छ्वासनिर्धूतनगप्रतात भीतं जगत्कृष्णमिदं ररक्ष त्वमप्रमेयोऽखिललोकसाक्षी त्वमव्ययः कारणकारणं च वेदाविकुण्ठास्त्वयि सर्व एव शेषोधराभृत्तव भक्तितो हि त्वामेव नत्वा परिपूजयन्तः सन्तो यजन्ते मनसा स्मरन्तः त्वय्येव भक्तिं परिकल्पयन्तो मुक्तिं भजन्ते परिवृत्तिहीनः अनेकरूपङ्घ्रिविलोचनस्त्वम् अनेकशीर्षश्रुतिबाहुजिह्वः अनन्तविज्ञानघनो ह्यनेकब्रह्माण्डहेतुः परमप्रकाशः तव प्रसादादविमुक्तमेतद्दृष्टं चिराद्यत्नवताखिलेश मुनिरुवाच एवं स्तुत्वा च सम्पूज्य प्रार्थयामास शङ्करः गतं विरहदुःखं मे प्राप्य वाराणसीं पुरीम् इदानीं सर्वदा रक्ष मद्भक्तांश्च पुरीमिमां विना प्रसादं ते न स्यात् काशीवासः कदाचन दण्डप्राणिर्भैरवस्य तेऽपि तस्य कृपा भवेत् तारकं ब्रह्म तस्यान्ते दिशामि च न चान्यथा माघमासी चतुर्थ्यां यो भौमवारे विदूदये अपूपैर्मोदकैरन्यैरूपचारैः प्रपूजयेत् संहृत्य तस्य संकष्टं स्तोत्रपाठेन यो नुयात् तस्यापि सकलान् कामान् यच्च लक्ष्मीमनेकधा य इदं प्रातरुत्थाय त्रिसन्ध्यं वापि भक्तितः पठेत् स्तोत्रं सकृद्वापि भुक्तिर्मुक्तिश्च तस्य च अन्वेषयित्वा सर्वार्थान् विदधासि नृणामिह अतो ढुण्ढिरिति ख्यातस्त्रिलोक्यं त्वं भविष्यसि ढुण्ढिरित्येव तं नाम मुक्तिदं पापनाशनं स्मरणात् सर्वकार्याणां सिद्धिदं च भविष्यति इति शिवकृता श्रीगणेशस्तुतिः। ॐ तत्सत् श्रीगणेशार्पणमस्तु। अथ श्री शिवकृता श्रीगणेशस्तुतिः। श्रीशिव उवाच त्वमेव विश्वेश्वर विश्वरूप विश्वं सृजत्स्यसि पासि देव शुभाशुभं कर्म निरीक्ष्य तस्य ददासि भोगं विविधं गणेश ब्रह्मेङ्गितात्ते जगतिं विधत्ते तद्रक्षणं चैव हरिस्थताहं संहारकारिह चराचरस्य विभागकृत्यं हि गुणत्रयस्य तव प्रसादाद्धरिरब्जजोऽपि शिवश्च शक्तो निजकर्मसिद्ध्यै त्वया विना वेदविवितिर्वृथा स्यात् त्वदीयशक्त्या सुरशत्रुनाशः अनन्तशक्तिः प्रकृतिः पुरा त्वं समर्च्य दुष्टं महिषं जगान यच्छ्वासनिर्धूतनगप्रतात भीतं जगत्कृष्णमिदं ररक्ष त्वमप्रमेयोऽखिललोकसाक्षी त्वमव्ययः कारणकारणं च वेदाविकुण्ठास्त्वयि सर्व एव शेषोधराभृत्तव भक्तितो हि त्वामेव नत्वा परिपूजयन्तः सन्तो यजन्ते मनसा स्मरन्तः त्वय्येव भक्तिं परिकल्पयन्तो मुक्तिं भजन्ते परिवृत्तिहीनः अनेकरूपङ्घ्रिविलोचनस्त्वम् अनेकशीर्षश्रुतिबाहुजिह्वः अनन्तविज्ञानघनो ह्यनेकब्रह्माण्डहेतुः परमप्रकाशः तव प्रसादादविमुक्तमेतद्दृष्टं चिराद्यत्नवताखिलेश मुनिरुवाच एवं स्तुत्वा च सम्पूज्य प्रार्थयामास शङ्करः गतं विरहदुःखं मे प्राप्य वाराणसीं पुरीम् इदानीं सर्वदा रक्ष मद्भक्तांश्च पुरीमिमां विना प्रसादं ते न स्यात् काशीवासः कदाचन दण्डप्राणिर्भैरवस्य तेऽपि तस्य कृपा भवेत् तारकं ब्रह्म तस्यान्ते दिशामि च न चान्यथा माघमासी चतुर्थ्यां यो भौमवारे विदूदये अपूपैर्मोदकैरन्यैरूपचारैः प्रपूजयेत् संहृत्य तस्य संकष्टं स्तोत्रपाठेन यो नुयात् तस्यापि सकलान् कामान्
यच्च लक्ष्मीमनेकधा य इदं प्रातरुत्थाय त्रिसन्ध्यं वापि भक्तितः पठेत् स्तोत्रं सकृद्वापि भुक्तिर्मुक्तिश्च तस्य च अन्वेषयित्वा सर्वार्थान् विदधासि नृणामिह अतो ढुण्ढीरिति ख्यातस्त्रिलोक्यं त्वं भविष्यसि ढुण्ढिरित्येव तं नाम मुक्तिदं पापनाशनं स्मरणात् सर्वकार्याणां सिद्धिदं च भविष्यति इति शिवकृता श्रीगणेशस्तुतिः। ॐ तत्सत् श्रीगणेशार्पणमस्तु। अथ श्री शिवकृता श्रीगणेशस्तुतिः। श्रीशिव उवाच त्वमेव विश्वेश्वर विश्वरूप विश्वं सृजत्स्यसि पासि देव शुभाशुभं कर्म निरीक्ष्य तस्य ददासि भोगं विविधं गणेश ब्रह्मेङ्गितात्ते जगतिं विधत्ते तद्रक्षणं चैव हरिस्थताहं संहारकारिह चराचरस्य विभागकृत्यं हि गुणत्रयस्य तव प्रसादाद्धरिरब्जजोऽपि शिवश्च शक्तो निजकर्मसिद्ध्ये त्वया विना वेदविवितिर्वृथा स्यात् त्वदीयशक्त्या सुरशत्रुनाशः अनन्तशक्तिः प्रकृतिः पुरा त्वं समर्च्य दुष्टं महिषं जगान यच्छ्वासनिर्धूतनगप्रतात भीतं जगत्कृष्णमिदं ररक्ष त्वमप्रमेयोऽखिललोकसाक्षी त्वमव्ययः कारणकारणं च वेदाविकुण्ठास्त्वयि सर्व एव शेषोधराभृत्तव भक्तितो हि त्वामेव नत्वा परिपूजयन्तः सन्तो यजन्ते मनसा स्मरन्तः त्वय्येव भक्तिं परिकल्पयन्तो मुक्तिं भजन्ते परिवृत्तिहीनः अनेकरूपङ्घ्रिविलोचनस्त्वम् अनेकशीर्षश्रुतिबाहुजिह्वः अनन्तविज्ञानघनो ह्यनेक ब्रह्माण्डहेतुः परमप्रकाशः तव प्रसादादविमुक्तमेतद्दृष्टं चिराद्यत्नवताखिलेश। मुनिरुवाच एवं स्तुत्वा च सम्पूज्य प्रार्थयामास शङ्करः गतं विरहदुःखं मे प्राप्य वाराणसीं पुरीम् इदानीं सर्वदा रक्ष मद्भक्तांश्च पुरीमिमां विना प्रसादं ते न स्यात् काशीवासः कदाचन दण्डप्राणिर्भैरवस्य तेऽपि तस्य कृपा भवेत् तारकं ब्रह्म तस्यान्ते दिशामि च न चान्यथा माघमासी चतुर्थ्यां यो भौमवारे विदूदये अपूपैर्मोदकैरन्यैरूपचारैः प्रपूजयेत् संहृत्य तस्य संकष्टं स्तोत्रपाठेन यो नुयात् तस्यापि सकलान् कामान् यच्च लक्ष्मीमनेकधा य इदं प्रातरुत्थाय त्रिसन्ध्यं वापि भक्तितः पठेत् स्तोत्रं सकृद्वापि भुक्तिर्मुक्तिश्च तस्य च अन्वेषयित्वा सर्वार्थान् विदधासि नृणामिह अतो ढुण्ढीरिति ख्यातस्त्रिलोक्यं त्वं भविष्यसि ढुण्ढिरित्येव तं नाम मुक्तिदं पापनाशनं स्मरणात् सर्वकार्याणां सिद्धिदं च भविष्यति इति शिवकृता श्रीगणेशस्तुतिः। ॐ तत्सत् श्रीगणेशार्पणमस्तु। अथ श्री शिवकृता श्रीगणेशस्तुतिः। श्रीशिव उवाच त्वमेव विश्वेश्वर विश्वरूप विश्वं सृजत्स्यसि पासि देव शुभाशुभं कर्म निरीक्ष्य तस्य ददासि भोगं विविधं गणेश ब्रह्मेङ्गितात्ते जगतिं विधत्ते तद्रक्षणं चैव हरिस्थताहं संहारकारिह चराचरस्य विभागकृत्यं हि गुणत्रयस्य तव प्रसादाद्धरिरब्जजोऽपि शिवश्च शक्तो निजकर्मसिद्ध्ये त्वया विना वेदविवितिर्वृथा स्यात् त्वदीयशक्त्या सुरशत्रुनाशः अनन्तशक्तिः प्रकृतिः पुरा त्वं समर्च्य दुष्टं महिषं जगान यच्छ्वासनिर्धूतनगप्रतात भीतं जगत्कृष्णमिदं ररक्ष त्वमप्रमेयोऽखिललोकसाक्षी त्वमव्ययः कारणकारणं च
वेदा विकुण्ठास्त्वयि सर्व एव शेषोधराभृत्तव भक्तितो हि त्वामेव नत्वा परिपूजयन्तः सन्तो यजन्ते मनसा स्मरन्तः त्वय्येव भक्तिं परिकल्पयन्तो मुक्तिं भजन्ते परिवृत्तिहीनः अनेकरूपङ्घ्रिविलोचनस्त्वम् अनेकशीर्षश्रुतिबाहुजिह्वः अनन्तविज्ञानघनो ह्यनेकब्रह्माण्डहेतुः परमप्रकाशः तव प्रसादादविमुक्तमेतद्दृष्टं चिराद्यत्नवताखिलेश। मुनिरुवाच एवं स्तुत्वा च सम्पूज्य प्रार्थयामास शङ्करः गतं विरहदुःखं मे प्राप्य वाराणसीं पुरीम् इदानीं सर्वदा रक्ष मद्भक्तांश्च पुरीमिमाम् विना प्रसादं ते न स्यात् काशीवासः कदाचन दण्डप्राणिर्भैरवस्य तेऽपि तस्य कृपा भवेत् तारकं ब्रह्म तस्यान्ते दिशामि च न चान्यथा माघमासी चतुर्थ्यां यो भौमवारे विदुदये अपूपैर्मोदकैरन्यैरूपचारैः प्रपूजयेत् संहृत्य तस्य संकष्टं स्तोत्रपाठेन यो नुयात् तस्यापि सकलान् कामान् यच्च लक्ष्मीमनेकधा य इदं प्रातरुत्थाय त्रिसन्ध्यं वापि भक्तितः पठेत् स्तोत्रं सकृद्वापि भुक्तिर्मुक्तिश्च तस्य च अन्वेषयित्वा सर्वार्थान् विदधासि नृणामिह अतो ढुण्ढिरिति ख्यातस्त्रिलोक्यं त्वं भविष्यसि ढुण्ढिरित्येव तं नाम मुक्तिदं पापनाशनं स्मरणात् सर्वकार्याणां सिद्धिदं च भविष्यति इति शिवकृता श्रीगणेशस्तुतिः। ॐ तत्सत् श्रीगणेशार्पणमस्तु। अथ श्री शिवकृता श्रीगणेशस्तुतिः। श्रीशिव उवाच त्वमेव विश्वेश्वर विश्वरूप विश्वं सृजत्स्यसि पासि देव शुभाशुभं कर्म निरीक्ष्य तस्य ददासि भोगं विविधं गणेश ब्रह्मेङ्गितात्ते जगतिं विधत्ते तद्रक्षणं चैव हरिस्थताहं संहारकारिह चराचरस्य विभागकृत्यं हि गुणत्रयस्य तव प्रसादाद्धरिरब्जजोऽपि शिवश्च शक्तो निजकर्मसिद्ध्यै त्वया विना वेदविवितिर्वृथा स्यात् त्वदीयशक्त्या सुरशत्रुनाशः अनन्तशक्तिः प्रकृतिः पुरा त्वं समर्च्य दुष्टं महिषं जगान यच्छ्वासनिर्धूतनगप्रतात भीतं जगत्कृष्णमिदं ररक्ष त्वमप्रमेयोऽखिललोकसाक्षी त्वमव्ययः कारणकारणं च वेदा विकुण्ठास्त्वयि सर्व एव शेषोधराभृत्तव भक्तितो हि त्वामेव नत्वा परिपूजयन्तः सन्तो यजन्ते मनसा स्मरन्तः त्वय्येव भक्तिं परिकल्पयन्तो मुक्तिं भजन्ते परिवृत्तिहीनः अनेकरूपङ्घ्रिविलोचनस्त्वम् अनेकशीर्षश्रुतिबाहुजिह्वः अनन्तविज्ञानघनो ह्यनेकब्रह्माण्डहेतुः परमप्रकाशः तव प्रसादादविमुक्तमेतद्दृष्टं चिराद्यत्नवताखिलेश। मुनिरुवाच एवं स्तुत्वा च सम्पूज्य प्रार्थयामास शङ्करः गतं विरहदुःखं मे प्राप्य वाराणसीं पुरीम् इदानीं सर्वदा रक्ष मद्भक्तांश्च पुरीमिमाम् विना प्रसादं ते न स्यात् काशीवासः कदाचन दण्डप्राणिर्भैरवस्य तेऽपि तस्य कृपा भवेत् तारकं ब्रह्म तस्यान्ते दिशामि च न चान्यथा माघमासी चतुर्थ्यां यो भौमवारे विदुदये अपूपैर्मोदकैरन्यैरूपचारैः प्रपूजयेत् संहृत्य तस्य संकष्टं स्तोत्रपाठेन यो नुयात् तस्यापि सकलान् कामान् यच्च लक्ष्मीमनेकधा य इदं प्रातरुत्थाय त्रिसन्ध्यं वापि भक्तितः पठेत् स्तोत्रं सकृद्वापि भुक्तिर्मुक्तिश्च तस्य च अन्वेषयित्वा सर्वार्थान् विदधासि नृणामिह
अतो ढुण्ढिरिति ख्यातस्त्रिलोक्यं त्वं भविष्यसि। ढुण्ढिरित्येव तं नाम मुक्तिदं पापनाशनं। स्मरणात् सर्वकार्याणां सिद्धिदं च भविष्यति। इति शिवकृता श्रीगणेशस्तुतिः। ॐ तत्सत् श्रीगणेशार्पणमस्तु।